अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। रूस देशात् तैलायात प्रकरणे भारतेन प्रदत्तं संयुक्तराज्य अमेरिका देशाय यूरोपीय संघाय च प्रत्युत्तरम्। आलोचनां कुर्वन्तः देशाः स्वयमेव कुर्वन्तः सन्ति रूस देशेन समं व्यापारम्। भारतम् आलक्ष्य वक्तव्यम् अनुचितम् अथ तर्कहीनम्। प्रधानमंत्री नरेंद्र मोदी अथ फिलीपीन्स देशस्य राष्ट्रपति फर्डिनेंड मार्कोस इत्येषः नवदिल्ल्यां द्विपक्षीय वार्तां कुर्याताम्। अनेकेषु क्षेत्रेषु सन्धिज्ञापनपत्रेषु हस्ताक्षरस्य अस्ति संभावना। अद्य समाचरिता स्यात् राष्ट्रिय जनतान्त्रिक संयुतेः संसदीय दलस्य मन्त्रणा। ऑपरेशन सिन्दूर इत्येतस्य विशेषाभियानस्य अनन्तरं प्रवर्तमान प्रावृट् सत्रे प्रथमं तावत् एकत्रिताः भवेयुः राष्ट्रिय जनतान्त्रिक संयुतेः सांसदाः। प्रवर्तन निदेशालय समक्षम् अद्य उपस्थितः स्यात् उद्योगपतिः अनिल अंबानी इत्येषः। दिल्ली स्थिते मुख्यालये 17,000 कोटि मूल्यस्य ऋणपरे भ्रष्टाचारे च धनाशोधन प्रकरणे भवेत् परिपृच्छ। अन्ते तावत् जेएमएम इत्येतस्य दलस्य संरक्षकस्य शिबू सोरेन इत्येतस्य अन्तिमसंस्कारः अद्य पैतृकग्रामे नेमरा इत्यत्र प्रदत्तं स्यात् अन्तिमनमनम्। झारखंड राज्ये तावत् त्रिदिनात्मकः राजकीयः शोकः घोषितं गतः। इदानीं वार्ताः विस्तरेण। रूस देशात् तैलायात प्रकरणे भारतीय विदेश मन्त्रालयस्य प्रवक्ता रणधीर जयसवालः तत्र आधिकारिक वक्तव्यं प्रकाशितवान्। अत्रान्तरे असौ उक्तवान् यत् संयुक्तराज्य अमेरिका देशाय यूरोपीय संघाय आलोचनां तत्र कुर्वन्तः देशाः स्वयमेव रूस देशेन समं व्यापारं कुर्वन्तः सन्ति। तत्र प्रधानमंत्री नरेंद्र मोदी अथ फिलीपीन्स देशस्य राष्ट्रपतिः फर्डिनेंड मार्कोस इत्येषः नवदिल्ल्यां द्विपक्षीय वार्तां कुर्याताम्। अत्रान्तरे अनेकेषु क्षेत्रेषु सन्धिज्ञापनपत्रेषु च हस्ताक्षरस्य संभावना अस्ति। तत्रैव फिलीपीन्स देशस्य राष्ट्रपतिः फर्डिनेंड आर मार्कोस इत्येषः 5 दिनात्मिकीं यात्राम् उद्दिश्य गतदिने एव भारतं सम्प्राप्तः। भारतं समागत्य फिलीपीन्स देशस्य राष्ट्रपतिः भारतं फिलीपीन्स देशस्य मित्रत्वेन प्रतिपादितवान्। असौ उक्तवान् यत् तदीया भारतयात्रा फिलीपीन्स देशवासिभ्यः महत्वपूर्णा भविष्यति। तावत् विदेशमन्त्री डॉक्टर एस जयशंकरः राजधान्यां दिल्ल्यां गतदिने फिलीपीन्स देशस्य राष्ट्रपतिं फर्डिनेंड आर मार्कोस इत्येतं मिलितवान्। अत्रान्तरे उभयोः देशयोः अनेके वरिष्ठाः अधिकारिणः अपि उपस्थिताः आसन्। प्रधानमंत्री नरेंद्र मोदी ऑगस्ट मासस्य 6 दिनाङ्के नवदिल्ली स्थिते कर्तव्यपथे स्थितं कर्तव्यभवनम् उद्घाटयिष्यति। ततः परं प्रधानमंत्री तत्र आयोजयिष्यमाणं सार्वजनिककार्यक्रमम् अपि सम्बोधयिष्यति। एतत् कर्तव्यभवनं प्रधानमन्त्रिणः आधुनिक-कुशल-नागरिक-केन्द्रित-शासनस्य दृष्टिकोणानुगुणं प्रशासनस्य प्रतिबद्धतां प्रदर्शयति। एषा परियोजना प्रशासनस्य व्यापक-प्राशासनिक-परिष्कारस्य प्रतीकत्वेन भविष्यति। कर्तव्यभवनम् एतत् विभिन्नमन्त्रालयान् विभागान् सहैव कृत्वा दक्षता-नवाचार-सहयोगं संवर्धिष्यति। अद्य राष्ट्रिय जनतान्त्रिक संयुतेः मन्त्रणा समाचरिता स्यात्। संसदीय दलस्य मन्त्रणायाम् एतस्याम् ऑपरेशन सिन्दूर इत्येतस्य विशेषाभियानस्य अनन्तरं प्रवर्तमान प्रावृट् सत्रे प्रथमं तावत् एकत्रिताः भवेयुः राष्ट्रिय जनतान्त्रिक संयुतेः सांसदाः इत्यवधेयम्। प्रधानमन्त्रिणः नरेंद्र मोदिनः नेतृत्वे केन्द्रप्रशासनं युवभ्यः आजीविकावसरप्रदानाय सततं प्रयासरतम् अस्ति। केन्द्रीय श्रम वृत्त्यवसर मन्त्री मनसुख माण्डविया इत्येषः लोकसभायां प्रश्नकालावधौ प्रतिपादितवान् यत् गते 6 मासावधौ एव 11 लक्षाधिक युवभ्यः वृत्त्यवसरमेलकानां माध्यमेन आजीविकावसरं प्रदत्तं गतम्।
एषा योजना देशम् आत्मनिर्भरं विकसितं च कर्तुं निर्धारितेषु पदक्रमेषु महत्वपूर्णा भूमिकां निभालयिष्यति। 10 साल में केवल 3 करोड़ रोजगार निर्माण हुआ था, जॉब निर्माण हुआ था, लेकिन रिजर्व बैंक ने क्राइम डेटा डिक्लेयर करा है। और रिजर्व बैंक आज से नहीं है, रिजर्व बैंक आज़ादी से के समय से है और प्रति वर्ष एम्प्लॉयमेंट के बारे में वो डेटा रिलीज करते हैं। माननीय अध्यक्ष महोदय, मुझे बताते हुए खुशी हो रही है कि पिछले 10 साल में रिजर्व बैंक के एस्टिमेट के अनुसार 17 करोड़ से अधिक युवाओं को जॉब प्राप्त हुई, रोजगार मिला। ये हमारी सरकार की युवा लक्ष्य नीति का परिणाम है। राष्ट्रपति भवने विभिन्न राज्यानां प्रतिष्ठिताः जनजातीयजनाः राष्ट्रपतिना द्रौपदी मुर्मू वर्यया संवादम् आचरितवन्तः। एते विभिन्न क्षेत्राणां प्रतिनिधित्वम् आवहन्ति। जनजातीय कार्य मंत्रालयेन आदिकर्मयोगी इत्यभियानं राष्ट्रपति भवने आयोजितं, यत्र एते उपस्थिताः अभवन्। कार्यक्रमं सम्बोधयन्ती राष्ट्रपतिः अवदत् यत् जनजातीय समुदायस्य शिक्षिताः जनाः कल्याणकारी योजनानां विषये जनान् जागरूकान् कुर्युः। इत्थं ते जागरूकाः भूत्वा लाभान्विताः भविष्यन्ति। अपि च शिक्षितैः तेषामपि उन्नयनं करणीयं ये विकासयात्रायां सम्प्रति पृष्ठतः चलन्ति। केंद्रीय आवास पौर कार्य विद्युन् मंत्री मनोहर लालः, जनजातीय कार्यमंत्री श्री जुएल ओरामः, जनजातीय कार्यमंत्रालये राज्यमंत्री श्री दुर्गादास उइके अपि अत्र समारोहे उपस्थिताः आसन्। प्रवर्तन निदेशालय समक्षम् अद्य उपस्थितः स्यात् उद्योगपतिः अनिल अंबानी इत्येषः। तावत् दिल्लीस्थिते मुख्यालये 17,000 कोटि मूल्यस्य ऋणपरे भ्रष्टाचारे अथ धनाशोधन प्रकरणे एतेन सह परिपृच्छा भवेत्। दिल्ली विधानसभायाः प्रावृट् सत्रं गतदिने समारब्धम्। दिल्ली विधानसभायाः प्रथमे दिने दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता कैग इत्याख्यं प्रतिवेदनद्वयं सदनपटलसम्मुखम् उपस्थापितवती। प्रतिवेदनद्वये एतस्मिन् एकं गतवर्षस्य राज्यसम्बद्धम् आर्थिकप्रतिवेदनम् अस्ति। तत्रैव द्वितीयं प्रतिवेदनं वेल्फेयर ऑफ बिल्डिंग एंड अंडर कंस्ट्रक्शन वर्कर्स इत्येतेन सम्बद्धम् अस्ति। एतत् प्रतिवेदनद्वयम् अपि अधिकृत्य अद्य दिल्ली विधानसभायां चर्चा समाचरिता स्यात्। अब श्रीमती रेखा गुप्ता माननीय मुख्यमंत्री अपने विभाग से संबंधित कार्यसूची के बिंदु क्रमांक 3 के उप बिंदु 1 में दर्शाए गए दस्तावेज की प्रतियां सदन पटल पर प्रस्तुत करेंगी। माननीय अध्यक्ष जी, मैं कार्यसूची के बिंदु क्रमांक 3 के उप बिंदु 1 में दर्शाए गए दस्तावेजों की प्रतियां सदन के पटल पर प्रस्तुत करती हूँ। तत्रैव दिल्ल्याः शिक्षामंत्री आशीष सूदः गतदिने दिल्ली विद्यालय शिक्षायाः अन्तर्गतं प्रतिमासं देयराशिम् अथ देयराशेः नियन्त्रणे पारदर्शितापादसम्बद्धं विधेयकं विधेयनसभायाम् उपस्थापितवान्। एतस्मिन् विधेयके अपि अद्य सदने चर्चा समाचरिता स्यात्। अभिभावक अपने बच्चों को लेकर फीस के लिए कोर्ट घूम रहे थे। हमने कठोर प्रावधानों के साथ अभिभावकों की एंट्री हो गई है फीस निर्धारण के खेल में। स्कूल का प्रिंसिपल या हेड ऑफ द स्कूल या मैनेजमेंट का एक व्यक्ति, 3 टीचर और 5 अभिभावक, जिसमें SC, ST, OBC, महिला आदि को रखना भी अनिवार्य है। ये लोग मिलकर 18 मानकों के आधार पर देखेंगे, स्कूल के रिकॉर्ड्स को देखेंगे, स्कूल को पैसे की जरूरत है या नहीं है, और यूनानिमस हर व्यक्ति को एक मत होना होगा, तब 3 साल की फीस बढ़ाने के लिए प्रावधान है। उत्तर प्रदेशस्य अनेकेषु जनपदेषु प्रबलवृष्टेः अनन्तरं जलाप्लावसङ्कटः गहनायते। प्रयागराजे अनारतवृष्टिकारणात् अनेकानि क्षेत्राणि जलमग्नानि जातानि, येन हि जलाप्लावस्थितिः समुत्पन्ना अस्ति। तत्र साहाय्योद्धारकार्याणि सततं प्रवर्तमानानि सन्ति। तत्रैव उत्तरप्रदेशस्य वाराणस्यां नद्यः सङ्कटचिह्नम् अतिक्रम्य प्रवहन्ति, येन जलाप्लावस्थितिः समुत्पन्ना अस्ति। गङ्गानद्याः जलस्तरवर्धनात् तत्र आपच्चिह्नम् अतिक्रम्य जलं वहति।
गंगया साकं वाराणस्यां वरुणगोमती नद्योः अपि जलस्तरः प्रवर्धितः। तटवर्तिक्षेत्रेषु वर्तमानानां जनानां कृते जनपदशासनं खाद्यसामग्र्यः अन्यानि आवश्यकवस्तूनि अपि उपलम्भयति। JMM इत्येतस्य दलस्य संरक्षकस्य शिबू सोरेन इत्येतस्य अन्तिमसंस्कारः अद्य निर्धारितः अस्ति। तदीये पैतृकग्रामे नेमरा इत्यत्र तस्मै अन्तिमनमनं प्रदत्तं स्यात्। झारखण्डराज्ये त्रिदिनात्मकः राजकीयः शोकः घोषितं गतः। तस्य पार्थिवशरीरं गतवासरे विशेषविमानेन दिल्लीतः रांचीं प्रत्यानीतः। दीर्घकालात् अस्वस्थः शिबू सोरेन इत्येषः विगत कतिपयदिनात् कृत्रिमश्वासप्रणाल्याम् आसीत्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।